श्री सूर्य हृदय स्तोत्र। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः साम संभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः साम संभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं। हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसम्। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्य मादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसम्। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः। सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य। मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः साम सम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्य मादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः साम सम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैः ऋग्यजुःसामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अधागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमा मापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं। प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जात यज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमाय ते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायते। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः।